जुक्ति संभृतम शक्ति युक्ति संभृतम भवतु भारतम शक्ति युक्ति संभृतम भवतु भारतम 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 भवतु भारतम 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 भवतु भारतम शस्त्रधारकम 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 भवतु भारतम शस्त्रधारकम भवतु भारतम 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 भवतु भारतम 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 भवतु भारतम रीति संस्कृतम नीति संस्कृतम रीति संस्कृतम नीति संस्कृतम रीति नीति संस्कृतम भवतु भारतम रीति नीति संस्कृतम भवतु भारतम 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 भवतु भारतम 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 भवतु भारतम कर्मनैष्ठिकम धर्मनैष्ठिकम कर्मनैष्ठिकम धर्मनैष्ठिकम कर्म धर्मनैष्ठिकम भवतु भारतम कर्म धर्मनैष्ठिकम भवतु भारतम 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 भवतु भारतम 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 भवतु भारतम भक्ति साधकम मुक्ति साधकम भक्ति साधकम मुक्ति साधकम भक्ति मुक्ति साधकम भवतु भारतम भक्ति मुक्ति साधकम भवतु भारतम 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 भवतु भारतम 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 भवतु भारतम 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 भवतु भारतम। धन्यवादः। अरविंद महोदय नाम अस्ति भवता? महोदय। अरविंद जी बहु बहु धन्यवाद, अति उत्तमं, बहु सम्यक् गीतं गीतं भवता। धन्यवादः। अस्तु तर्हि अद्य अस्माभिः ह्यः किं किं पठितं कः वदिष्यति? अस्माभिः ह्यः किं किं पठितम्? क्रियापदानि 10 लकार। पठति पठिष्यसि पठति पठिष्यसि लिखति लिखिष्यति खादति खादिष्यति नयति नेष्यति वदति वदिष्यति। एकवचनं तस्य एकवचनं बहुवचनम् इत्यपि वयं चिन्तनं कृतवन्तः, अभ्यासं कृतवन्तः। पठिष्यति पठिष्यन्ति, सः पठिष्यति ते पठिष्यन्ति, एषा पठिष्यति एते पठिष्यन्ति, कः पठिष्यति के पठिष्यन्ति, भवान् पठिष्यति भवन्तः पठिष्यन्ति, सा पठिष्यति ताः पठिष्यन्ति, एषा पठिष्यति एताः पठिष्यन्ति, कः पठिष्यति काः पठिष्यन्ति, भवती पठिष्यति भवत्याः पठिष्यन्ति, अहं पठिष्यामि वयं पठिष्यामः। अभ्यास किया है सब लोगों ने? किसने अभ्यास किया है? कौन कौन शब्द बोलेगा? मैंने किया। नाम वदन्तु। सीमा पाठक। महोदय। सा भवती तो करिष्यति, अहं जानामि। वदतु तथा भवती एव आरम्भं करोतु। धाराप्रवाहरूपेण वक्तव्यम्। सा वदिष्यन्ति ते वदिष्यन्ति एषा वदिष्यन्ति एते वदिष्यन्ति कः वदिष्यन्ति के तिष्ठतु तिष्ठतु। सः वदिष्यति
भवती वदिष्यन्ति इति बहुवचनं वदति तत्र। सा वदिष्यति ते वदिष्यन्ति। सा वदिष्यति ते वदिष्यन्ति एषा वदिष्यति एते वदिष्यन्ति का वदिष्यति के वदिष्यन्ति भवान् वदिष्यति भवन्तः वदिष्यन्ति एषा एषा चिन्तयिष्यति एता चिन्तयिष्यन्ति। एताः चिन्तयिष्यति सा चिन्तयिष्यति ताः चिन्तयिष्यन्ति भवतु चिन्तयिष्यति भवत्या चिन्तयिष्यन्ति सा गच्छति ते गच्छन्ति। गुरुजी अहं वदामि। अलका। आम् गुरुजी। वाह, बहु सम्यक्। श्रीमा पाठक महोदय बहु सम्यक् अभ्यासः कृतः। एवमेव धारा प्रवाहिता आगच्छेत् अस्माकं सम्भाषणे। इदानीम् अलका वदिष्यति, वदतु। सः पठिष्यति ते पठिष्यन्ति सा पठिष्यति ताः पठिष्यन्ति शुचि पठिष्यति शुच्याः पठिष्यन्ति रामः गमिष्यति रामाः गमिष्यन्ति सः पठिष्यति ते पठिष्यन्ति रामाः गच्छन्ति रामः गमिष्यन्ति सः खादिष्यति ते खादिष्यन्ति एषः खादिष्यन्ति एषः खादिष्यति एते खादिष्यन्ति। एते खादिष्यन्ति। अन्य कोऽपि अस्ति शूरवीर धीर गंभीर? अन्य कोऽपि पागल बाबा अस्ति अस्माकं ग्रुप मध्ये? हरि ओम महोदय जी। नमो नमः आदरणीय जी। अस्माकं ग्रुप मध्ये सर्वे अपि पागल बाबा सन्ति, जानन्ति? जी जी। पागल इत्युक्ते जो एक्चुअल चीज को पाले वो पागल। पाना है लक्ष्य को गंभीरता से। जी जी। जो गंभीरता से अपने लक्ष्य के प्रति रहे और उसको पाले। तो पा माने पाना है, गल माने बात, गा माने गंभीरता से, जी ला जी। माने लक्ष्य को। बहुत अच्छे, ठीक है जी। आप ये आपने म्यूट कर लीजिए आवाज, आप अपनी आवाज म्यूट कर लीजिए। जी कर। हाँ, तो कौन कौन है पागल जिनको गंभीरता से लक्ष्य को पाना है, वो वाक्य बोले। कोई नहीं है, चलिए आगे बढ़ते हैं फिर। वयम प्रातः काले उत्तिष्ठामः आम गुरुजी। अथवा मध्याह्ने उत्तिष्ठामः? प्रातः काले। प्रातः काले किं कुर्मः? उत्तिष्ठामः। वयम प्रातः काले उत्तिष्ठामः। प्रातः काले उत्थाय किं कुर्मः? कार्यं करिष्यामि। दन्तधावनम्। उत्थाय दन्तधावनम्। हस्तदर्शनं करिष्यामि। सर्वप्रथम वयम हस्तदर्शनं कुर्मः। हस्तदर्शनं यदि न कुर्वन्ति तर्हि आरम्भं कुर्वन्तु। वयम उत्तिष्ठामः, साक्षात् पूर्वं हस्तदर्शनं कुर्मः, पुनः एवं कुर्मः, पुनः मुखे एवं स्थापय, सम्यक् भवति। एवं करणीयं, यदि न कुर्वन्ति करणीयम्। और श्लोकाः अपि वक्तव्याः। कराग्रे वसते लक्ष्मी, कः स्मरति? करमध्ये गुरुजी। कराग्रे वसते लक्ष्मी, कराग्रे वसते लक्ष्मी, करमध्ये सरस्वती, करमूले भवेद गौरी। करमूले प्रभाते करदर्शनम् भवेद गौरी। करदर्शनम्।
करमूले तु गोविंद प्रभाते कर दर्शनम एवं तरी एवं प्रभात दर्शनं करणीयम। करमूले किम कराग्रे वसते, कराग्रे कर के अग्रभाग में, वसते लक्ष्मी, कर मध्य सरस्वती, तो लक्ष्मी भी चाहिए और क्या चाहिए, सरस्वती भी चाहिए। सरस्वती। और करमूल है तो गोविंदा, गोविंद भगवान की भी कृपा चाहिए, बिना उनके तो कुछ होना ही नहीं। तो माँ सरस्वती, लक्ष्मी और ईश्वर की कृपा पाने के लिए हस्त दर्शन बहुत जरूरी है, क्योंकि यहाँ पे लक्ष्मी का वास है। जब पैसे गिनते हैं तो ऐसे ही तो गिनते हैं, ए भैया काम कराना है इसका ध्यान रखना, ऐसा बोलते हैं ना, कृपया ध्यानम ददातु एतदपि आं ददातु महोदय। वदन्ति उत न। आं महोदय वदन्ति। यदि पुस्तकं पठामः तो गुरुजी कक्षायां वदति, यदा वयं कक्षायां भवामः उत्तिष्ठतु, हाँ अलका उत्तिष्ठतु, पुस्तकं पठतु, अलका किं करोति, एवं हस्ते पुस्तकं स्वीकरोति। अब ये देखिए हाथ में ये जगह पे आ गई ना पुस्तक, आधार, इसीलिए कहा कराग्रे वसते लक्ष्मी, कर मध्ये सरस्वती, करमूले तु गोविंद प्रभाते कर दर्शनम, प्रभाते कर दर्शनम। प्रातः काले वयम उत्तिष्ठामः, सर्वप्रथम किं कुर्मः, वयम हस्त दर्शनम कुर्मः। किं कुर्मः, हस्तदर्शनं कुर्मः। अनन्तरं किं कुर्मः, समुद्र वसने देवी पर्वत स्तन मंडले, माँ किम् अस्ति, धरती माता, कुर्मः प्रणमाम नमः, वयम मातरम नमामः, प्रणामं कुर्मः। साक्षात् आरंभे हस्त दर्शनं कुर्मः, पुनः पृथ्वी मातु स्पर्शं कुर्मः, अनन्तरं किं कुर्मः, हस्तक्षालनं मुखक्षालनं, पुनः वयं किं कुर्मः, दन्तकूर्चं स्वीकुर्मः। पुनः दन्तकूर्चाः किमस्ति एतत्, ये किमस्ति, दन्तकूर्चः अस्ति, किमस्ति, दन्तकुर्चः दन्तकूर्चः अस्ति। पुनः हरि ओं महोदय, म्यूट् कुर्वन्तु कृपया, हाँ ध्वनि बहु गुञ्जायमानः भवति। दन्तकूर्चेन दन्तधावनं कुर्मः। किं कुर्मः, दन्तकूर्चेन दन्तधावनं कुर्मः। यदा कोऽपि मिलति तदा प्रातः प्रातः किं वदामः, सुप्रभातं महोदय। यदा आरंभे कश्चित् मिलति तर्हि सुप्रभातं माताजी, सुप्रभातं पिताजी, सुप्रभातं भ्राताजी, तो सुप्रभातं मातामही जी, सुप्रभातं पितामही, सर्वेभ्यो वयं सुप्रभातं वदामः। किं वदामः, सुप्रभातम्। और यदा एवं ओहो पतितं क्षम्यताम्, यदा दोषः भवति तदा किं कुर्मः वयं, क्षम्यताम्। यदा कश्चित् क्षम्यतां वदति तदा वयं किं कुर्मः, चिंता मास्तु, चिंता मास्तु। यदा कोऽपि किमपि वस्तु ददाति तर्हि धन्यवादः, और यदा कोऽपि धन्यवादः वदति तदा वयं किं वदामः, स्वागतम्। एतादृश लघु लघु शिष्टवाक्यानां वयं व्यवहार पदानां प्रयोगं वयं कुर्मः। सम्यक् अस्ति। आं महोदय। इदानीं कः आगतवान् अस्माकं लक्ष्यं प्राप्तुम्। ईशाना किं करोति, तर्हि प्रातः प्रातः उत्थानं भवति, हस्तदर्शनं कुर्मः, मातुः पादस्पर्शं कुर्मः, दन्तधावनं कुर्मः। यदि कश्चित् मिलति तर्हि किं कुर्मः, सुप्रभातं महोदय अथवा महोदया। इतः परं वयम् अग्रे गच्छामः। तो एवं
वयं प्रातः काल आरभ्य एवं दिनचर्यां कर्तुं शक्नुमः खलु? सभी लोग करेंगे इसी तरह से कल से आं महोदय। सर्वे अपि। तो कल से सभी लोग सुप्रभातम बोलेंगे पूरे परिवार में सबको। क्या बोलेंगे? सुप्रभातम। हस्त दर्शन करेंगे? आं महोदय। करोमि। अच्छा, धरती माता जी का स्पर्श? आं महोदय करोमि। इतने अपराध करते हैं फिर भी माता जी कभी कुछ कहती नहीं है, सब सहती रहती हैं। ये है माँ, धरती माँ। आम गुरुजी। चलिए आगे चलते हैं। ये क्या है? दन्तकुच्छ। ये क्या है? दन्तः। आप क्या करें? दन्तकुच्चेन दन्तधावनम्। धावनम कुर्मः। दंत धावनम। तो दंत तो ना धावन्ति। दन्तकुर्जः। हाँ, दंतानाम उपरि ऐसा धावति जाता है दंत धावनम इति। तो दन्तकूर्चेन। अब दंत धावन का साधन किमस्ति? दन्तकूर्चन। दन्तकूर्चः। तथा अत्र किम्? अद्य वयं तृतीया विभक्ते अभ्यासं करिष्यामः। दन्तकूर्चेन दन्तधावनं कुर्मः। वयं कथं कुर्मः दन्तधावनं? दन्तकूर्चेन दन्तधावनं कुर्मः। कथं कुर्मः? दन्तकूर्चेन दन्तधावनं कुर्मः। दन्तकूर्चः दन्तकूर्चे अस्ति। किमस्ति? चषकः। चषकेन किं कुर्मः? जलं जलं पिबामः। चषकेन वयं किं कुर्मः? जलं जलं पिबामः। चषकेन वयं जलं पिबामः। कथं जलं पिबामः? चषकेन जलं पिबामः। कथं जलं पिबामः? चषकेन जलं पिबामः। चषकेन कथं जलं पिबामः अथवा केन जलं पिबामः? चषकेन जलं पिबामः। केन जलं पिबामः? चषकेन जलं पिबामः। कथं दन्तधावनं कुर्मः? दन्तकूर्चेन दन्तकूर्चेन दन्तधावनं कुर्मः। कथं दन्तधावनं कुर्मः? दन्तकूर्चेन दन्तधावनं कुर्मः। हाँ, केन शृणुमः वयं? कथं शृणुमः? कर्णेन कथं शृणुमः? कर्णेन शृणुमः। कथं शृणुमः वयं? कर्णेन कथं शृणोति? कथं शृणोति? कर्णेन शृणुमः। कथं शृणुमः वयं? कर्णेन शृणुमः कर्णेन शृणुमः। कार्यं कुर्मः। हस्तेन कार्यं कुर्मः। कथं कार्यं कुर्मः? हस्तेन कार्यं कार्यं कुर्मः। इदानीम् अभ्यासं कुर्मः वयम्। एवं तृतीया विभक्ति कुत्र प्रयोगः भवति, कस्मिन् कार्ये वाक्यानि कथं भवन्ति इति वयं चिन्तनं कृतवन्तः, है ना? इदानीं चषकः अस्ति, जलम् अस्ति, मुखम् अस्ति। इदानीं जलपानस्य साधनं किं? चषकः। अतः चषकेन जलं पिबामः। चषकः चषकेन। दण्डः हस्तः हस्तेन दन्तकूर्चः दन्तकूर्चेन दन्तकूर्चेन। दन्तफेनः दन्तफेनेन फेनेन। दन्तफेनेन। चमसः चमसेन चमसः चमसेन। बोलते रहिए, चमसः चमसेन दन्तकूर्चः दन्तकूर्चेन करदीपः करदीपेन करदीपेन। करदीपः करदीपेन करदीपेन। मार्गः मार्गेण केशवः केशवेन। रमेशः गणेशेन। गणेशः। हमें एन जोड़ देना है। गणेशः गणेशेन, रमेशः रमेशेन, सुरेशः सुरेशेन, आनंद आनंदेन। सब सर्वत्र एन जोड़ते चले जाइए फटाफट। गणेशः गणेशेन। गणेशेन हाँ। आनंदः
आनन्देन गणेशेन ग्रामः रामेण रामेण रामः आनन्देन ग्रामः कर्णः कर्णेन कर्णेन चषकः चषकेन तेन चषकेन हस्तः कर्णेन हस्तेन चमसः चषकेन चमसेन चमसेन चमसे पश्यन्तु इदानीं वयं तेन पुल्लिङ्ग शब्दानां प्रयोगं कृतवन्तः यथा विसर्गः अस्ति चमसेन मार्गः चषकः ग्रामः हस्ता रामः केशवः आनन्दः सर्वेषां सर्वत्र येनेनेनेनेनेनेन इति प्रयोगः भविष्यति सम्यक् अस्ति एवमेव आं महोदय भोजनं कुर्वन्ति भोजनं भोजनं कुर्वन्ति न न भोजने किं किं भवति भोजनं भोजने किं किं भवति वदन्तु रोटिका दुग्धं व्यञ्जनम् रोटिका भवति शाकं भवति सूपा भवति द्विदलं भवति जलं भवति एवं भवति खलु आं महोदय तो रोटिकां कथं खादन्ति शुष्कं वा अथवा किमपि शाकेन सह खादन्ति शाकेन शाकेन सह हा अस्तु शाकेन गुडं खादन्ति गुडं आं गुरुजी गुरेण गुड खादन्ति गुड आं आं गुरुजी गुडं कथं खादन्ति रोटिकया वा अथवा एवमेव रोटिका केचन रोटिकया गुडं खादन्ति कथं खादन्ति रोटिकाय गुरं खादति रोटिकया गुडं खादन्ति गन्धं पश्यन्ति गन्ध आं अब इसमें बहु किमपि अस्ति एवं गन्ध पश्यामि कथम् आगच्छति अहं नासिकया गन्धम् अवगच्छामि नासिका अस्ति नासिका नासिका अस्ति एतत् किम् अस्ति एषा का नासिका नासिका ईशाना एषा का ये किम् अस्ति एतत् किम् अस्ति एतत् किम् हाँ अहं नासिकया अस्ति अहं नासिकया गन्धं स्वीकरोमि गन्धम् अत्र दुर्गन्धि आगच्छति अहं नासिकया गन्धं स्वीकरोमि एतत् किम् अस्ति जानन्ति स्थालिका रोटी दिगन्तिम् रोटिका दृश्यते तब रोटिकया और अत्र किम् अस्ति अत्र गुडं अहं रोटिकया गुडं खादामि अहं रोटिकया गुडं खादामि शाकेन अहं रोटिकया शाकं न खादामि रोटिकया गुडं खादामि साहित्यकाला अस्ति खलु बहु सम्यक् भवति अन्ये वदन्तु रोटिका रोटिकया नासिका नासिकया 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 रोटिका रोटिकया नासिका नासिकया पत्रिका पत्रिकया पत्रिका पत्रिकया पत्रिकया पेटिका पेटिकया थालिका स्थालिकया स्थालिकया थालिकया मर्चिका मरीचिकया स्थालिकया मर्चिकया मर्चिकया उपसेचनं करोमि मर्चिकया शाकं करोमि आम् कश्मीरी मर्चिका तेन शाकं कुर्मः उपरि गच्छतु एवं पेटिका पेटिकया मर्चिका मर्चिकया तथैव एक किमस्ति लेखनी लेखनी लेखन्या एतत् किमस्ति
अहम लेखन्या लिखामि। अहम हम लेखनी लेखन्या लिखामि। लेखनी द्वारा लिखामि तरी लेखन्या। लेखनी लेखन्या लेखन्या लेखन्या। अंगुली अंगुल्या। अंगुल्या लेखनी लेखन्या। लेखन्या द्रोणी द्रोण्या द्रोण्या मार्जनी मार्जन्या मार्जन्या सम्मार्जनी। सम्मार्जन्या अंगुली अंगुल्या अंगुल्या नदी नद्या या विद्या। सम्यक् तथैव अहं पुस्तकं स्वीकरोमि। अहं पुस्तकेन पतितम्। अस्तु। अहं धनेन वस्तु स्वीकरोमि। धनमस्ति किमस्ति? आम गुरुजी धनम धनमस्ति। अहं धनेन पुस्तकं क्रीणामि। धनं ददामि पुस्तकं क्रीणामि। क्रीडामि धनं ददामि अहं धनेन पुस्तकं पुस्तकं क्रीडामि क्रीणामि। अहं धनेन भूमिं स्वीकरोमि। भूमि क्रीणामि। अहं धनेन वायुयानं क्रीणामि। अहं धनेन वस्त्रं क्रीणामि। सम्यक् अस्ति। धनं धनेन, पुस्तकं पुस्तकेन, पुस्तकेन वस्त्रं वस्त्रेण। अहं वस्त्रेण वस्त्रेण शरीरम् आच्छादयामि। वस्त्रं वस्त्रेण, अहं वस्त्रेण शरीरम् आच्छादयामि। इदानीं किञ्चित् अवगतं स्यात्। पुस्तकं पुस्तकेन, चषकः चषकेन, लेखनी लेखन्या, नदी नद्या, पत्रिका पत्रिकया, रोटिका रोटिकया, स्थालिका स्थालिकया। अब भवन्तः किं किं कुर्वन्ति, कथं कुर्वन्ति? अहं द्विचक्रिकया विद्यालयं गच्छामि। अहं बसयानेन आपणं गच्छामि। आप किस किस से क्या क्या करते हैं बताइए। क्या कर करके बताइए। भवन्तः किं किं कुर्वन्ति वदन्तु। अहं नासिक्या जिघ्रामि अहं नासिकया जिघ्रामि। अन्य वदन्तु। बोलिए अहम फटाफट। संगणकयन्त्रे दुग्धं मापयामि। अहम अहं द्विचक्रिका गृहं गच्छामि। द्विचक्रिकया अहम धनेन पुस्तक सुन लो पहले एक वाक्य सुन लिया करो ध्यान से। अहम संगणक यंत्रेण मापनं करोमि। अहम द्विचक्रिकया विद्यालयं गच्छामि। बोलिए आगे। अहम धनेन पुस्तकं क्रीणामि। बहुत अहम बढ़िया। धनेन दूरवाणीं स्वीकरोमि। अहम धनेन लेखनी स्वीकरोमि। अहम दूरवाणी कक्षां स्वीकरोमि। वाण्याः कक्षां स्वीकरोमि। बालकः दण्डेन शुनकं ताडयति। वृद्धः दण्डेन चलति। वृद्धः दण्डेन चलति। अन्य वदन्तु। अहं नेत्रेण दूरचित्रवाणीं पश्यामि। अहं नेत्रेण दूरवाणीं पश्यामि। अति उत्तमम्। अहं दुग्धेन भगवान् अभिषेक करोमि। उत्तमम्। अहं दुग्धेन अभिषेकं करोमि। बहु सम्यक्। धन्यवाद गुरुजी। बहु सम्यक्। अस्तु। ह्यः अस्माभिः धातुरूपाणां कृते कण्ठस्थं कर्तुम् उक्तमासीत्। 10 लकारान् वयं पठितवन्तः। अद्य 10 लकारान् कः श्रावयति? आम गुरुजी अहम स्मरामि। कः
किम् अलका अलका वदतु। आं गुरुजी 10 लकारानपि लट् वदतु। लकार हम्म। लट् लकार भवति भवतः भवन्ति भवसि भवथः भवथः भवामि भवा लिट् लकार बभूव बभूवतुः बभूवुः बभूविथ बभूवथुः बभूव बभूव बभूवीव बभूवीम। लुट् लकार भविता भवितारौ भवितारः भवितासि भवितास्थः भवितास्था भवितास्मि भविताश्व भविताश्वः। लिट् लकार भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः। लुट् लकार भवतु भवतां भवन्तु भव भवतं भवत भवानि भवाव भवाम। अभवत् लङ् लकार अभवत् अभवताम् अभवन् अभवः अभवतम् अभवत अभवम् अभवाव अभवाम। विधिलिङ् लकार भवेत् भवेतां भवेयुः भवेः भवेतं भवेत् भवेयं भवेव भवेम। आशीष आशीर्लिंग लकार भूयात् भूयास्तां भूयासुः भूयाः भूयास्तं भूयास्त भूयाशं भूयास्व भूयास्म। लुंग लकार अभूत अभूतं अभूतम व। लिंग लकार अभविष्यत् अभविष्यताम् अभविष्यन् अभविष्यः अभविष्यतम् अभविष्यत् अभविष्यम् अभविष्याव अभविष्याम। अलका जी बहु सम्यक् परिश्रमं करोति। अनन्तरम् इतः परं वैष्णवी जी अस्ति वा? वैष्णवी जी अन्य कोऽपि वक्तुम् इच्छति? 10 लकारान् कोऽपि वदति? कोऽपि अन्य वक्तुम् इच्छति? गुरुजी 5 लकार याद है। हाँ 5 बोलो, कोई नहीं, जितने हैं उतना तो बोलो। भवति भवत लिट् लकार भवति भवता भवन्ति भवसि भवथ भवत भवामि भवाव भवामः। लङ् लकार अभवत् अभवताम् अभवन् अभव अभव अभवतम् अभवत् अभवम् अभवाव अभवाम। लिट् लकार भविष्यकाल भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथा भविष्यत् भविष्यामि भविष्याव भविष्यामि। लोट् लकार भवतु भवतां भवन्तु भव भवतं भवत् भवानि भवाव भवाम। अस्तु, तर्हि अद्यतन सूचना अस्ति। अद्यतन लघु समाचारम् अहं वदामि। वयं जानीमः यत् नूतन संसद स्थानस्य निर्माणस्य कृते पूजनं जातम् अस्ति। तथा च ब्रजघट्टे अन्नपूर्ण व्याकरण विद्यालये केचन अतिथयः अद्य प्रविष्टा, यतोहि श्वः सोमवती अमावास्या अस्ति गंगा स्नानाय। तथा च अन्नपूर्णा व्याकरण विद्यालये अद्य आरभ्य क्रीडा आरब्धा अस्ति। शैत्यकालः इतोपि वर्धिता अस्ति। सर्वे अपि तूलिकायाम् एकत्र भूत्वा स्वास्थ्यस्य रक्षणं कुर्वन्तः सन्ति। अद्यतन समाचारः अत्रैव समाप्ताः भवन्ति। शुभरात्रि, नमस्कारः। अद्यतन कक्षाम् अत्रैव वयं समापयामः।